గం గణపతయే నమః. శ్రీమాత్రే నమః. ఓం శ్రీ సాయిరామ్. కల్పవృక్షం ఛానల్ ప్రేక్షకులకి స్వాగతం. మీ అందరికీ సూర్యభగవానుడి పుట్టినరోజు శుభాకాంక్షలు. సూర్యభగవానుడికి పుట్టినరోజున రథసప్తమిగా చెప్పబడుతోంది. మాఘశుద్ధ సప్తమి చాలా విశేషమైనది. రథసప్తమి పూజా విధానం ఇలా చేస్తే మన కష్టాలన్నీ కూడా తొలగిపోతాయి. హిందూ సంప్రదాయాలలో సూర్యారాధనకి ఎంతో ప్రాముఖ్యత ఉంది. అయితే రథసప్తమి సందర్భంగా కొన్ని ప్రత్యేక విధి విధానాలతో స్నానం ఆచరించటం, పూజ చేయటం, కొన్ని వస్తువుల్ని దానం ఇవ్వటం వల్ల విశేషమైన ఫలితాలను పొందవచ్చని పెద్దలు చెబుతున్నారు. రథసప్తమి రోజు చేసే స్నానం, దానం 7 జన్మల పాపములని, దోషాలని, దరిద్రములని తొలగింపచేస్తాయిట. అందువల్ల రథసప్తమి రోజు ప్రత్యేక స్నానం చేయాలి. ఎలాగంటే జిల్లేడి ఆకులు కానీ చిక్కుడు ఆకులు కానీ శిరస్సున భుజాల మీద పెట్టుకొని తల స్నానం చేయాలి. జిల్లేడి ఆకులు సూర్యభగవానుడికి ఇష్టమైనవి. ఈ విధమైన ప్రత్యేక స్నానం 7 రకాలైన పాపాలని తొలగిస్తుందిట అని పెద్దలు తెలియజేస్తున్నారు. సూర్య ఆరాధన అసలు మనం ఎలా చేయాలి తెలుసుకుందాం. స్నానం చేసిన తర్వాత మీ ఇంటి ఆవరణలో ఒంటి చక్రం ఉన్న రథాన్ని ఏర్పాటు చేసుకోవాలి. మధ్యలో సూర్యబింబాన్ని ఏర్పాటు చేసి సింధూరంతో సూర్యుణ్ణి అలంకరించాలి. తర్వాత చిక్కుడు కాయలతో, ఎర్రటి పుష్పములతో పూల రథం ఏర్పాటు చేయాలి. 7 చిక్కుడుకాయలు గుర్రాలుగా ఏర్పాటు చేయాలి. పొయ్యి మీద ఆవు పిడకలు ఉంచి ఆవు పాలతో కొద్దిగానైనా పొంగలి తయారు చేయాలి. తరువాత రథం మధ్యలో ఎర్రటి పుష్పాన్ని ఉంచి పూజ మొదలు పెట్టాలి. సూర్యనారాయణ్ణి అష్టోత్తరం చదవటం, సూర్య భగవానునికి 12 సార్లు అర్ఘ్యం వదలటం చేయాలి. సూర్య భగవానునికి పండ్లు, పాయసం, కొబ్బరికాయ, తాంబూలం సమర్పించి స్వామివారికి ధూప దీప నైవేద్యానంతరం ప్రసాదం కుటుంబ సభ్యులు అందరూ కూడా స్వీకరించాలి. సూర్య భగవానుడికి ప్రీతికరమైన రథసప్తమి రోజున ఎవరికైనా ఒకరికి గొడుగు కానీ చెప్పులు కానీ దానం ఇవ్వటం చాలా మంచిది. ఇలా చేస్తే జీవితంలో ఉన్న కష్టాలన్నీ తొలగిపోతాయి. సూర్యుడి సంపూర్ణ అనుగ్రహం లభిస్తుందిట. ఆయురారోగ్యాలు కలిగి కష్టాలన్నీ జీవితంలో నుండి తొలగిపోయి ఉన్నత స్థాయికి వెళ్తారని పెద్దలు తెలియజేస్తున్నారు. బృహతే నమః ఓం బ్రహ్మణే నమః ఓం ఐశ్వర్యదాయ నమః ఓం శర్వాయ నమః ఓం హరిదస్వాయ నమః ఓం శౌరయే నమః ఓం దశదిక్షర్ప్రకాశాయ నమః ఓం భక్తావశ్యాయ నమః ఓం ఓజస్కరాయ నమః ఓం జైనే నమః ఓం జగదానందహేతవే నమః ఓం జన్మ మృత్యు జరా వ్యాధివర్జితాయ నమః ఓం ఔచ్యస్థాన సమారూఢ రథస్థాయ నమః ఓం అసురారయే నమః ఓం కమనీయకరాయ నమః ఓం ఆబ్జవల్లభాయ నమః ఓం అంతర్బహిఃప్రకాశాయ నమః ఓం అచింత్యాయ నమః ఓం ఆత్మరూపిణే నమః ఓం అచ్యుతాయ నమః ఓం అమరేశాయ నమః ఓం పరంజ్యోతిషే నమః ఓం అహస్కరాయ నమః ఓం రవయే నమః ఓం పరమాత్మనే నమః ఓం తరుణాయ నమః ఓం వరేణ్యాయ నమః ఓం గ్రహాణాం పతయే నమః ఓం భాస్కరాయ నమః ఓం ఆదిమధ్యాంతరహితాయ నమః ఓం సౌఖ్యప్రదాయ నమః ఓం సకలజగతాం పతయే నమః ఓం సూర్యాయ నమః ఓం కవయే నమః ఓం నారాయణాయ నమః ఓం పరేశాయ నమః ఓం తేజోరూపాయ నమః ఓం శ్రీం హిరణ్యగర్భాయ నమః ఓం హ్రీం సంపత్కరాయ నమః ఓం ఐం ఇష్టార్థదాయ నమః ఓం అనుప్రసన్నాయ నమః ఓం శ్రీమతే నమః ఓం శ్రేయసే నమః ఓం భక్తకోటి సౌఖ్యప్రదాయినే నమః ఓం। ॐ निखिलागमवेद्याय नमः। ॐ नित्यानन्दाय नमः। ॐ श्री सूर्यनारायणस्वामिने नमः। ॐ श्री सूर्यनारायण छाया उषादेवी सहित सूर्यनारायणस्वादेताभ्यो नमः। नानाविध परिमलपत्र दूर्वाक्षत पुष्पाक्षत पूजान् समर्पयामि नमः। नानागन्धैः सुसम्मतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। श्री सूर्यनारायण स्वादेताभ्यो नमः। धूपमाग्रापयामि। साध्यं त्रिवर्ति संयुक्तं वह्निना योजितं प्रियं गृहाणां मङ्गलं दीपं त्रैलोक्यतिमिरापहं भक्त्या दीपं देवाय परमात्मने त्राहि मां नरकात् घोरा दीपं ज्योतिर्नमोऽस्तु ते। श्री छाया उषादेवी सहित सूर्य नारायण स्वादेताभ्यो नमः। दीपं दर्शयामि। धूपदीप अनन्तरं शुद्ध आचमनीयं समर्पयामि। अवसन्नैवेद्यं सौद्रण्यं भर्गो देवस्य धियो न प्रदसच्चन्दोतन प्रपञ्चयामि। अमृतमस्तु अमृतोपसरणमसीं। श्री सूर्यनारायण छाया उषादेवी सूर्यनारायण स्वादेताभ्यो नमः। अवसरार्थं दाडिमीफलनिवेदनान् नारिकेलफलनिवेदनान् कमलाफलनिवेदनान् क्षीरपायसान्न निवेदनान् समर्पयामि नमः। ओम मध्ये उदकपानीयं समर्पयामि नमः। ओम भोगे फलैश्च कर्पूरं ॐ हिरण्यभात्रं मधु पूर्णं दधाते मधव्यवसाने ते एकदात् ब्रह्मण उपहरते एकदैव यजमान आयुस्तजो ददाते साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठिकं राज्यं महाराज्यमाधिपत्यम् ऐकं समस्तपर्यायिष्यात् सार्वभौमा सार्वायुषः अन्ताथ परार्धात् पृथिवी समुद्रपर्यन्ता एकरालते सस्करं बलवन्तं प्रभुत्वं तमे एव राज्याद्रसङ्कीर्णागाः स्वपतिर्नराणां सुमङ्गल्यं सततं दीर्घमायुः। श्री छाया उषादेवी सूर्यनारायण स्वादिताभ्यो नमः। आनन्दकर्पूर नीराजनं दर्शयामि नमः। रमारमण गोविंदो हर, आंजनेय वरद गोविंदो हर, अक्रूर वरद गोविंदो हर, गोविंद गोविंद। आसं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। नमः प्रभाकराय नमः सहस्रांशवे नमः त्रिलोचनाय नमः हरिदस्वाय नमः विभावसवे नमः दिनकराय नमः द्वादशात्मकाय नमः त्रिमूर्तये नमः सूर्यनारायण स्वामिने नमः। विद्वान् बलिशस्य तस्यः तमेवं विद्वान् अमृतः भवति नान्यः पन्था अयनाय विद्यते। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयेत्। चम्पकैः शतपत्रैश्च कल्हारैः करवीरैकैः पाटलैर्भुकुलैर्गृह कुसुमाञ्जलिं श्री सूर्यनारायण स्वामिने नमः। सुवर्णदिव्यमन्त्रपुष्पाणि समर्पयामि नमः। स्वामी संपूर्ण फलदो भव। श्री सूर्यनारायण स्वामिने नमः। ऋतुफलां समर्पयामि नमः। नमस्तिवाकर नमस्तुभ्यं पापं नाशय भास्करां त्रयीमयाय विश्वात्मा गृहाणार्घ्यं नमोऽस्तु ते। सिन्धूरवर्णाय सुमण्डलाय नमोऽस्तु। वज्राभरणाय तुभ्यं पद्माभनेत्राय सुपङ्कजाय ब्रह्मेन्द्र नारायण कारणाय सरक्तवर्णं सुसुवर्णतोयं सुकुङ्कुमाद्यं सकुसुमं पुष्पं प्रदात्तमादाय सहेम पात्रं प्रसत्यमर्घ्यं भगवान् प्रसीद। ॐ मित्राय नमः। इदमर्घ्यं समर्पयामि। ॐ रवये नमः। रवये नमः। इदमर्घ्यं समर्पयामि। ॐ सूर्याय नमः। इदमर्घ्यं समर्पयामि। ॐ भानवे नमः। इदमर्घ्यं समर्पयामि। ॐ खगाय नमः। इदमर्घ्यं समर्पयामि। ॐ उष्णे नमः। इदमर्घ्यं समर्पयामि। ॐ हिरण्यगर्भाय नमः। इदमर्घ्यं समर्पयामि। ॐ मरीचाय नमः। इदमर्घ्यं समर्पयामि। ॐ आदित्याय नमः। इदमर्घ्यं समर्पयामि। ॐ सवित्रे नमः। इदमर्घ्यं समर्पयामि। ॐ अर्काय नमः। इदमर्घ्यं समर्पयामि। ॐ भास्कराय नमः। इदमर्घ्यं समर्पयामि नमः। अतः प्रार्थनां विनतानतनयो देवः सर्वसाक्षि जगत्पतिः सप्तास्या सप्तरज्जुः अरुणो मे प्रसीदतु। नमः पङ्कजहस्ताय नमः पङ्कजमालिने नमः पङ्कजनेत्राय भास्कराय नमो नमः। नमस्ते पद्महस्ताय नमस्ते वेदमूर्तये नमस्ते देवदेवेश नमस्ते सर्वकामदाम्। ॐ मंत्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देवा परिपूर्णं तदस्तु ते। अनया ध्यान आवाहनादि परमदात्वा वैकल्य धन्वादा यत् न्यूनतम अतिरिक्तं तत्पर्यं क्षन्तुमर्हसि। यस्य मृत्यानामोक्त्य तपः पूजां क्रियादिषु न्यूनतं संवृतां व्याधि सद्यो वन्दे तमच्युतम्। कायेन वाचा मनसेन्द्रियोर्वा बुद्ध्यात्मना प्रकृतेः स्वभावात् करोमि यद्यकलं परमै परस्मै नारायणेति समर्पयामि। अनेन मया कृतपुरुषसूक्तविधान पूर्वक ध्यान आवाहनादि षोडशोपचार पूजानेन सपरिवार समेत पद्मिनी उषा छाया समेत श्री सवितृसूर्यनारायण स्वामी सुप्रीत सुप्रसन्ना वरदा भवतु। सर्वं श्री सूर्यनारायण स्वामिदेवतार्पणमस्तु। श्री सूर्यनारायण स्वामिदेवता प्रसादं शिरसा गृह्णामि। सहस्र परमादेवी शतमूला शताङ्कुरा सर्वगुं हरदो मम पापं दूर्वा दुःस्वप्ननाशने। सूर्यनारायण स्वामिदेवता प्रसादं फलसिद्धिरस्तु। ॐ शान्ति शान्ति शान्तिः। सर्वे जना सुखिनो भवन्तु।